ॐ ग्लौं गः गों गणेशाय ऋणं चिन्दी वरेण्यं हं नमः फट्। ॐ ग्लौं गः गों गणेशाय ऋणं चिन्दी वरेण्यं हं नमः फट्। ॐ ग्लौं गः गों गणेशाय ऋणं चिन्दी वरेण्यं हं नमः फट्। ॐ ग्लौं गः गों गणेशाय ऋणं चिन्दी वरेण्यं हं नमः फट्। ॐ ग्लौं गः गों गणेशाय ऋणं चिन्दी वरेण्यं हं नमः फट्। ॐ ग्लौं गः गों गणेशाय ऋणं चिन्दी वरेण्यं हं नमः फट्। ॐ ग्लौं गः गों गणेशाय ऋणं चिन्दी वरेण्यं हं नमः फट्। ॐ ग्लौं गः गों गणेशाय ऋणं चिन्दी वरेण्यं हं नमः फट्। ॐ ग्लौं गः गों गणेशाय ऋणं चिन्दी वरेण्यं हं नमः फट्। ॐ ग्लौं गः गों गणेशाय ऋणं चिन्दी वरेण्यं हं नमः फट्। ॐ ग्लौं गः गों गणेशाय ऋणं चिन्दी वरेण्यं हं नमः फट्। ॐ ग्लौं गः गों गणेशाय ऋणं चिन्दी वरेण्यं हं नमः फट्। ॐ ग्लौं गः गों गणेशाय ऋणं चिन्दी वरेण्यं हं नमः फट्। ॐ ग्लौं गः गों गणेशाय ऋणं चिन्दी वरेण्यं हं नमः फट्। ॐ ग्लौं गः गों गणेशाय ऋणं चिन्दी वरेण्यं हं नमः फट्। ॐ ग्लौं गः गों गणेशाय ऋणं चिन्दी वरेण्यं हं नमः फट्। ॐ ग्लौं गः गों गणेशाय ऋणं चिन्दी वरेण्यं हं नमः फट्। ॐ ग्लौं गः गों गणेशाय ऋणं चिन्दी वरेण्यं हं नमः फट्। ॐ ग्लौं गः गों गणेशाय ऋणं चिन्दी वरेण्यं हं नमः फट्। ॐ ग्लौं गः गों गणेशाय ऋणं चिन्दी वरेण्यं हं नमः फट्। ॐ ग्लौं गः गों गणेशाय ऋणं चिन्दी वरेण्यं हं नमः फट्। ॐ ग्लौं गः गों गणेशाय ऋणं चिन्दी वरेण्यं हं नमः फट्। ॐ ग्लौं गः गों गणेशाय ऋणं चिन्दी वरेण्यं हं नमः फट्। ॐ ग्लौं गः गों गणेशाय ऋणं चिन्दी वरेण्यं हं नमः फट्। ॐ ग्लौं गः गों गणेशाय ऋणं चिन्दी वरेण्यं हं नमः फट्। ॐ ग्लौं गः गों गणेशाय ऋणं चिन्दी वरेण्यं हं नमः फट्। ॐ ग्लौं गः गों गणेशाय ऋणं चिन्दी वरेण्यं हं नमः फट्। ॐ ग्लौं गः गों गणेशाय ऋणं चिन्दी वरेण्यं हं नमः फट्। ॐ ग्लौं गः गों गणेशाय ऋणं चिन्दी वरेण्यं हं नमः फट्। ॐ ग्लौं गः गों गणेशाय ऋणं चिन्दी वरेण्यं हं नमः फट्। ॐ ग्लौं गः गों गणेशाय ऋणं चिन्दी वरेण्यं हं नमः फट्। ॐ ग्लौं गः गों गणेशाय ऋणं चिन्दी वरेण्यं हं नमः फट्। ॐ ग्लौं गः गों गणेशाय ऋणं चिन्दी वरेण्यं हं नमः फट्। ॐ ग्लौं गः गों गणेशाय ऋणं चिन्दी वरेण्यं हं नमः फट्। ॐ ग्लौं गः गों गणेशाय ऋणं चिन्दी वरेण्यं हं नमः फट्। ॐ ग्लौं गः गों गणेशाय ऋणं चिन्दी वरेण्यं हं नमः फट्। ॐ ग्लौं गः गों गणेशाय ऋणं चिन्दी वरेण्यं हं नमः फट्। ॐ ग्लौं गः गों गणेशाय ऋणं चिन्दी वरेण्यं हं नमः फट्। ॐ ग्लौं गः गों गणेशाय ऋणं चिन्दी वरेण्यं हं नमः फट्। ॐ ग्लौं गः गों गणेशाय ऋणं चिन्दी वरेण्यं हं नमः फट्। ॐ ग्लौं गः गों गणेशाय ऋणं चिन्दी वरेण्यं हं नमः फट्। ॐ ग्लौं गः गों गणेशाय ऋणं चिन्दी वरेण्यं हं नमः फट्। ॐ ग्लौं गः गों गणेशाय ऋणं चिन्दी वरेण्यं हं नमः फट्। ॐ ग्लौं गः गों गणेशाय ऋणं चिन्दी वरेण्यं हं नमः फट्। ॐ ग्लौं गः गों गणेशाय ऋणं चिन्दी वरेण्यं हं नमः फट्। ॐ ग्लौं गः गों गणेशाय ऋणं चिन्दी वरेण्यं हं नमः फट्।
ॐ ग्लौं गः गों गणेशाय ऋणं चिन्दिवरेण्यं हं नमः फट्। ॐ ग्लौं गः गों गणेशाय ऋणं चिन्दिवरेण्यं हं नमः फट्। ॐ ग्लौं गः गों गणेशाय ऋणं चिन्दिवरेण्यं हं नमः फट्। ॐ ग्लौं गः गों गणेशाय ऋणं चिन्दिवरेण्यं हं नमः फट्। ॐ ग्लौं गः गों गणेशाय ऋणं चिन्दिवरेण्यं हं नमः फट्। ॐ ग्लौं गः गों गणेशाय ऋणं चिन्दिवरेण्यं हं नमः फट्। ॐ ग्लौं गः गों गणेशाय ऋणं चिन्दिवरेण्यं हं नमः फट्। ॐ ग्लौं गः गों गणेशाय ऋणं चिन्दिवरेण्यं हं नमः फट्। ॐ ग्लौं गः गों गणेशाय ऋणं चिन्दिवरेण्यं हं नमः फट्। ॐ ग्लौं गः गों गणेशाय ऋणं चिन्दिवरेण्यं हं नमः फट्। ॐ ग्लौं गः गों गणेशाय ऋणं चिन्दिवरेण्यं हं नमः फट्। ॐ ग्लौं गः गों गणेशाय ऋणं चिन्दिवरेण्यं हं नमः फट्। ॐ ग्लौं गः गों गणेशाय ऋणं चिन्दिवरेण्यं हं नमः फट्। ॐ ग्लौं गः गों गणेशाय ऋणं चिन्दिवरेण्यं हं नमः फट्। ॐ ग्लौं गः गों गणेशाय ऋणं चिन्दिवरेण्यं हं नमः फट्। ॐ ग्लौं गः गों गणेशाय ऋणं चिन्दिवरेण्यं हं नमः फट्। ॐ ग्लौं गः गों गणेशाय ऋणं चिन्दिवरेण्यं हं नमः फट्। ॐ ग्लौं गः गों गणेशाय ऋणं चिन्दिवरेण्यं हं नमः फट्। ॐ ग्लौं गः गों गणेशाय ऋणं चिन्दिवरेण्यं हं नमः फट्। ॐ ग्लौं गः गों गणेशाय ऋणं चिन्दिवरेण्यं हं नमः फट्। ॐ ग्लौं गः गों गणेशाय ऋणं चिन्दिवरेण्यं हं नमः फट्। ॐ ग्लौं गः गों गणेशाय ऋणं चिन्दिवरेण्यं हं नमः फट्। ॐ ग्लौं गः गों गणेशाय ऋणं चिन्दिवरेण्यं हं नमः फट्। ॐ ग्लौं गः गों गणेशाय ऋणं चिन्दिवरेण्यं हं नमः फट्। ॐ ग्लौं गः गों गणेशाय ऋणं चिन्दिवरेण्यं हं नमः फट्। ॐ ग्लौं गः गों गणेशाय ऋणं चिन्दिवरेण्यं हं नमः फट्। ॐ ग्लौं गः गों गणेशाय ऋणं चिन्दिवरेण्यं हं नमः फट्। ॐ ग्लौं गः गों गणेशाय ऋणं चिन्दिवरेण्यं हं नमः फट्। ॐ ग्लौं गः गों गणेशाय ऋणं चिन्दिवरेण्यं हं नमः फट्। ॐ ग्लौं गः गों गणेशाय ऋणं चिन्दिवरेण्यं हं नमः फट्। ॐ ग्लौं गः गों गणेशाय ऋणं चिन्दिवरेण्यं हं नमः फट्। ॐ ग्लौं गः गों गणेशाय ऋणं चिन्दिवरेण्यं हं नमः फट्। ॐ ग्लौं गः गों गणेशाय ऋणं चिन्दिवरेण्यं हं नमः फट्। ॐ ग्लौं गः गों गणेशाय ऋणं चिन्दिवरेण्यं हं नमः फट्। ॐ ग्लौं गः गों गणेशाय ऋणं चिन्दिवरेण्यं हं नमः फट्। ॐ ग्लौं गः गों गणेशाय ऋणं चिन्दिवरेण्यं हं नमः फट्। ॐ ग्लौं गः गों गणेशाय ऋणं चिन्दिवरेण्यं हं नमः फट्। ॐ ग्लौं गः गों गणेशाय ऋणं चिन्दिवरेण्यं हं नमः फट्। ॐ ग्लौं गः गों गणेशाय ऋणं चिन्दिवरेण्यं हं नमः फट्। ॐ ग्लौं गः गों गणेशाय ऋणं चिन्दिवरेण्यं हं नमः फट्। ॐ ग्लौं गः गों गणेशाय ऋणं चिन्दिवरेण्यं हं नमः फट्। ॐ ग्लौं गः गों गणेशाय ऋणं चिन्दिवरेण्यं हं नमः फट्। ॐ ग्लौं गः गों गणेशाय ऋणं चिन्दिवरेण्यं हं नमः फट्। ॐ ग्लौं गः गों गणेशाय ऋणं चिन्दिवरेण्यं हं नमः फट्। ॐ ग्लौं गः गों गणेशाय ऋणं चिन्दिवरेण्यं हं नमः फट्। ॐ ग्लौं गः गों गणेशाय ऋणं चिन्दिवरेण्यं हं नमः फट्।
ॐ ग्लौं गः गों गणेशाय ऋणं चिन्दी वरेण्यं हम नमः फट्। ॐ ग्लौं गः गों गणेशाय ऋणं चिन्दी वरेण्यं हम नमः फट्। ॐ ग्लौं गः गों गणेशाय ऋणं चिन्दी वरेण्यं हम नमः फट्। ॐ ग्लौं गः गों गणेशाय ऋणं चिन्दी वरेण्यं हम नमः फट्। ॐ ग्लौं गः गों गणेशाय ऋणं चिन्दी वरेण्यं हम नमः फट्। ॐ ग्लौं गः गों गणेशाय ऋणं चिन्दी वरेण्यं हम नमः फट्। ॐ ग्लौं गः गों गणेशाय ऋणं चिन्दी वरेण्यं हम नमः फट्। ॐ ग्लौं गः गों गणेशाय ऋणं चिन्दी वरेण्यं हम नमः फट्। ॐ ग्लौं गः गों गणेशाय ऋणं चिन्दी वरेण्यं हम नमः फट्। ॐ ग्लौं गः गों गणेशाय ऋणं चिन्दी वरेण्यं हम नमः फट्। ॐ ग्लौं गः गों गणेशाय ऋणं चिन्दी वरेण्यं हम नमः फट्। ॐ ग्लौं गः गों गणेशाय ऋणं चिन्दी वरेण्यं हम नमः फट्। ॐ ग्लौं गः गों गणेशाय ऋणं चिन्दी वरेण्यं हम नमः फट्। ॐ ग्लौं गः गों गणेशाय ऋणं चिन्दी वरेण्यं हम नमः फट्। ॐ ग्लौं गः गों गणेशाय ऋणं चिन्दी वरेण्यं हम नमः फट्। ॐ ग्लौं गः गों गणेशाय ऋणं चिन्दी वरेण्यं हम नमः फट्। Please do subscribe to this channel and press the bell icon. Please do share this with your near and dear ones so that we can together figure out the third largest religion of the world.